कवचम् अस्य श्रीवाराहीकवचस्य त्रिलोचनऋषिः अनुष्टुप्छन्दः देवता ॐ बीजं ग्लौं शक्तिः स्वाहेतिकीलकं मम शत्रुविनाशनार्दे जपे विनियोगः ध्यानं ध्यातेन्द्रनीलवर्णाभां चन्द्रसूर्याग्निलोचनां विधिविष्णुहरेन्द्रादि मातृभैरवसेवितां ज्वलन्मनिगणप्रोक्ता मकुटामाविलम्भितां अस्त्रशस्त्राणि सर्वाणि तत्तत्कार्योचितानि च एतत्समस्तैर्विविधं बिभ्रतीं मुसलं हलं पात्वा हिंस्रान्हिकवचं मुक्तिमुक्तिफलप्रदम् पटे त्रिसन्ध्यं रक्षार्थं घोरशत्रुनिवृत्तिदं वार्तालिमे शिरः पातु घोराहीपालमुत्तमं नेत्रेवराहवदना पातु कर्णौ तदाञ्जनी ग्राना मेरुन्दिनी पातु मुखं मे पातु झन्दिनी पातु मे मोहिनी जिह्वां स्तम्भिनी कन्दमादरात् स्कन्दौ मे पञ्चमी पातु भुजौ महिषवाहना सिंहारूढाकरौ पातु कुचौ कृष्णमृगाञ्चिता मृगाञ्चिता नाभिञ्च शङ्किनी पातु पृष्ठदेशे तु चक्रिणी खड्गं पातु चकट्यां मे मेढ्रं पातु चकेदिनी गुदं मे क्रोधिनी पातु जगनं स्तम्भिनी तदा चण्डोश्चण्डोश्चोरुयुगं जानुनीशत्रुमर्धिनी जङ्गाद्वयं भद्रकाली महाकाली च गुल्मयोः पादाद्यङ्गुलिपर्यन्तं पातु चोन्मत्तभैरवी सर्वाङ्गा मे सदा पातु कालसङ्कर्षणि तथा युक्तायुक्ता स्थितं नित्यं सर्वपापात्ममुच्यते सर्वे समत्यसंयुक्तं भक्तरक्षणतत्परं समस्तदेवता सर्वं सव्यं विष्णो पुरार्धने सर्वशत्रुविनाशाय शूलिना निर्मितं पुरा सर्वभक्तजनाश्रित्या सर्वविद्वेषसंहति वाराही कवचं नित्यं त्रिसन्ध्यं ह्यपटेन्नरः तदाविधं भूतगना न स्पृशन्ति आपदशत्रुचोरादि ग्रहदोषाश्च सम्भवाः माता पुत्रं यदा वत्सं धेनुः पक्ष्मेव तदाङ्गमेव वाराही रक्षा रक्षाति सर्वदा रक्षा रक्षा सर्वदा श्री श्रीवार देवी नमः